वन्दे सूर्यशशाङ्कवाहननयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं शान्तं पद्मासनस्थं शशिधरमुकुतं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुभभयदं दक्षिणाङ्गे महान्तं नागं पाशं च घण्टादमरुकसहितं चाकुशं वामभागे नानालङ्कारयुक्तं स्फटिकमननिभं पार्वतीशं नमामि। साम्ब सदाशिवाय नमः। ध्यानं समर्पयामि। नमः ओं बोले उमापति महादेव की। आवाहनं समर्पयामि, आसनं समर्पयामि, पाद्यमर्घ्यमाचमनीयं समर्पयामि। अस्य श्री महागणपतये महासाम्ब सदाशिवाय नमः। ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमन्यवभूतोत ईशवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यां ददे नमः। यातिषु शिवतमा शिवं बभूवते धनुः शिवाशरव्याय तव तया नो रुद्रमृदया। याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिशाकशिः। यामीशुं गिरिशं तहस्ते विवर्षस्तवे शिवां किरित्ततां कुरु माहि वंशीः पुरुषं जगतः। शिवेन वजसा त्वा गिरिशा चावधामसि यथा नः सर्वमिज्जगदयक्ष्मगं सुमना सदा। अध्यवोचति वक्ता प्रथमो देव्योऽभिषक अहिगश्च सर्वान् चम्बयन् सर्वाश्रयातु धान्यः। असो यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये क्षेमागुं रुद्र अवितो दिक्षोक्षताः सहस्रशो वैशागुं हे दहीमहे। असो यो वसर्पति नीलग्रीवो विलोहितः उतेनं गोपा अदृशन्नदृशन्नुदहार्यः। उतेनं विश्वाभूतानि सदृष्टो मृदयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीदुषे। अथो ये अस्य सत्त्वानोऽहं तेभ्यो कर्णं महः। प्रवंशधन्वनस्तमभयोरात्नियोज्यां यास्य ते हस्त इषवा पराता भगवो वप। अवतत्वधनुस्त्वगुं सहस्राक्षशिधे शिधे निशीलशल्यानां मुखा शिवो नः सुमना भव। विज्जं धनुः कपर्दिनो विशल्यो वानवागुं वत। अनीशन्नस्यैषवा आभुरस्य निषङ्गतिः। याते हेतिर्मिर्धुष्टं हस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज। नमस्ते अश्वायुधाय नातताय ऋष्टवे। उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य श्रीस्तवारे अस्मन्निदेहितं शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालग्निकालाय कालग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो। वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। स्वस्पिञ्जराय तुषीमते पथीनां पतये नमो नमो। बभ्लुषाय विद्यादिनेनानां पतये नमो नमो। हरिकेशायोपवीतने पुष्टानां पतये नमो नमो। भवस्य हेत्ये जगतां पतये नमो नमो। रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः। सूताय हन्ताय वनानां पतये नमो नमो। रोहिताय स्तपतये वृक्षाणां पतये नमो नमो। मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो। भवन्तये वारिवस्कृतायौषधीनां पतये नमो नमः। उच्छेर्घोषाय कृन्दयते पथीनां पतये नमो नमः। वृत्तवीताय धावते सद्मनां पतये नमः। नमः सहमानाय निव्याधन आव्याधिनीनां पतये नमो नमः। बहुवाय निषङ्गने स्तेनानां पतये नमो नमो। निषङ्गन इषधीमते तस्कराणां पतये नमो नमो।
वञ्चते परिवञ्चते सायुनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रकाविभ्यो जगावं सद्भ्यो मुश्रतां पतये नमो नमः सद्भ्यो नक्तं शरिभ्यः प्रकृन्तानां पतये नमो नमः उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो नमः विषुमध्यो धन्वाविभ्यश्च भो नमो नमः आतन्वानेभ्यः प्रत्यधानेभ्यश्च भो नमो नमः आयच्छद्भ्यो वृषजद्भ्यश्च भो नमो नमः सद्भ्यो विद्यद्भ्यश्च भो नमो नमः आसीनेभ्यः शयानेभ्यश्च भो नमो नमः ग्रद्भ्यश्च भो नमो नमः सक्षद्भ्यो धावद्भ्यश्च भो नमो नमः सभाभ्यः सभापतिभ्यश्च भो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च भो नमः नमः आव्यादिनीभ्यो विविद्यन्तिभ्यश्च भो नमो नमः गणाभ्यस्तृगंहतिभ्यश्च भो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च भो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च भो नमो नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च भो नमो नमो व्रतेभ्यो व्रतेभ्यश्च भो नमो नमो व्रतेभ्यो व्रतपतिभ्यश्च भो नमो नमः सेनाभ्यः सेनानिभ्यश्च भो नमो नमः सङ्गृहीतृभ्यश्च भो नमो नमो सक्षद्भ्यो व्रतकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमो नमः कुञ्जेष्टेभ्यो निशारेभ्यश्च भो नमो नमः दन्वकृभ्यश्च भो नमो नमो मृगयुभ्यः श्वनिभ्यश्च भो नमो नमः शुभ्यः श्वपतिभ्यश्च भो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय शितिकन्ताय च नमः कपर्दने च व्युक्तकेशाय च नमः सहस्राक्षाय शतधन्वने च नमो गिरिशाय च शिबिविष्टाय च नमो मेदुष्टमाय चेषुमते च नमो हस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्ध्याय च समृद्ध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्म्याय च वसन्याय च नमः स्रोतस्याय च दीप्त्याय च नमो ज्येष्ठाय कनिष्ठाय च नमः पूर्वजाय च पर्जाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च बुद्नियाय च नमो शोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्व्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमः वन्याय च कक्षाय च नमः श्रवाय च प्रतिशवाय च नमः शाशुरथाय च नमः शूराय च विभिन्दते च नमो वर्मणे च विरूतने च नमो बेल्ववे च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमिषाय च नमो धूताय च प्रहिताय च नमो निषङ्गने ईशुते च नमः तीक्ष्णीशवे चायुधने च नमः स्वायुधाय च सुधन्वने च नमः पट्याय च पट्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वेषण्टाय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्षाय च नमो मेद्याय च विद्युत्याय च नमः ईर्ध्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च सोमाय च रुद्राय च नमः साम्राय च ऋणाय च नमः शङ्काय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदाय च धूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्त्याय च कुल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोतरणाय च नमः आताराय च लाढ्याय च नमः षष्ट्याय च फेन्याय च नमः सकित्याय च प्रवाह्याय च नमः इन्याय च प्रपट्याय च नमः किगंशलाय च क्षयनाय च नमः कपर्दने च पुलस्तये च नमः गोष्ट्याय च गृह्याय च नमः सर्प्याय च गिह्याय च नमः काट्याय च गर्भरीष्टाय च नमो हृदयाय च निविष्ट्याय च नमः पागं सभ्याय च रजस्याय च नमः च हृत्याय च नमो लभ्याय च लप्याय च नमः पूर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णषध्याय च नमो पगुरमानाय च भिघ्नते च नमः आखिरते च प्रखिरते च नमो किर्केभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विशिन्वकेभ्यो नमः आनिर्हतेभ्यो नमः आमिवकेभ्यः
प्रापे अन्धसस्पते दरिद्रनीललोहित येषां पुरुषाणामेषां पशूनामाभिर्मारोमो येषां किञ्चनाममत या ते रुद्र शिवा तनु शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृदजीवसे हिमागुं रुद्राय तपसे कपर्दिने क्षयद्धीराय प्रभरामहे मतिं यथा नः शमस्वब्दुपते चतुष्पते विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृदानो रुद्रोतनो मयस्करीक्षयद्धीराय नमसावधे मतिं यच्छं च योश्च मनुराय चेपिता तदिश्यां तव रुद्र प्रणीतो मानो महान्तमुतमानो अर्भकं मानो उक्षन्तमुतमानो उक्षितं मानो वदेः पितरं मोतमातरं प्रियामानस्तनवो रुद्रीरिषः मानस्तोकेतनये मानो आयुष्मान् अश्विश्वरीरिषः वीरान् मानो रुद्रभामितो वजीर्भविष्मन्तो नमसावधेमते आराक्ते गोक्तन उद्भूरिशग्ने क्षयद्धीराय सुं नमस्मेते अस्तु रक्षा च नो अदीच्च देव बृह्यदा शर्म यच्च दुर्वराः स्तोयीश्वितं गर्तसुदं युवान् मुग्रं मृदाजरित्वे रुद्रस्तमानो अन्यन्ते अस्मिन् वपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परिद्वेषस्य दुर्मतिर्घायोः अवस्थिरामगवध्यस्वनुष्व तनयाय मृदया मीरुष्टमशिवित्तमा शिवो न सोमना भव हर मे वृक्ष आयुधन्यदाय कृतं वसान आचर पिनाकं बिभ्रदागिः विकिरिर्विलोहिता नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोऽन्यस्मिन् वपन्तुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचि मुखाकृति सहस्राणि सहस्रशो ये रुद्र अरिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्मिन् हत्यर्णवेऽन्तरिक्षे भवा अदि नीलग्रीवाः शितकण्ठाः शर्वा अधा क्षमाचरः नीलग्रीवाः शितकण्ठा देवगुं रुद्र उपस्थितः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहितः ये भूतानामधिपतयो विशखा सह कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पतां प्रतिरक्ष ऐलवृद्धायव्युतः कीर्तानि प्रचरन्ति सृकावन्तो निषङ्गनः य एतावन्तस्य भूयागुंसस्य दशो रुद्रवितस्तिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये देवीशामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणादश प्रतिशीर्दशो दीचीर्दशो वास्तेभ्यो नमस्ते नो मृतयन्तु तम् विष्णो यस्तनो वो संवेदनाम्बि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव वन्दना मृत्योर्मोक्षयमामृतात् यो रुद्रो अग्रो यो अप्सय ओषधीशो यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टिः यश्च सुसुधन्वा यो विश्वस्य क्षेते वेशजस्वा यक्ष्वा महेशो ओ मनसाय रुद्रं नमो ओ देवमुसुरं दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तर अयं मे विश्वभे एषजो युगं शिवाभिर्मर्शनः ये ते सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तान्यद्य समायया सर्वनवेजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे पाहि प्राणानां ग्रन्थऋषि रुद्रो मा विशान्तकः तेनानेनाप्यायस्व नमो रुद्राय विष्णवे मृत्योर्मे पाहि सदाशिवो पतये नमः गणपतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रं सज्जो जातं प्रबध्यामि सज्जो जाताय वे नमो नमः भवे भवे नाति भवे भवस्य मां भवोद्भवाय नमः
वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रवचनाय नमः सर्वभूतदमनाय नमो मनोमनाय नमः अघोरेभ्यो तघोरेभ्यो अघोरघोरतरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अष्टरुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ईशान सर्वविद्यानां ईशान सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपते अम्बिकाय पते उमापते पशुपतये नमो नमः
Vigneshwar Bhagavan ki. So we'll do the Pran Pratishta Puja to Bhagwan Ganesha. Today is Vinayak Chaturthi, although the Lord never takes birth. Ganpati Bhagavan, I've always explained this, but we have to do it time and again. God never takes birth and God never dies. But the Lord has to come in a form that we can connect with, and relate to. So there are many forms of Ganesha. We have done so many videos on this. 20-something forms of Ganesha I've explained on YouTube. It's posted there, so can't do that today. But we will do Ganesh Bhagwan Puja and understand a little bit why we worship Ganesha. The most common story, the Puranic story we can connect to, is when Ma Parvati was alone and she needed protection. And then from her body, because Parvati Devi was just not a princess. She didn't just look nice, and she doesn't just wear makeup. She was a yogi, a tapasvi. And from her body, through her yogic powers, she created, this is the Puranic version of the story, she created Vinayak. And when Bhagwan was born, of course, from her body, that is the form she take, right? Just like you take clay, you can make a diya out of clay, you can make a murti out of clay, you can make a pot out of clay. Similarly, there is Adi Ganesha. Adi Ganesha is in the energy form. Because when you think of it, when Shiv Bhagwan and Ma Parvati were getting married, they performed Ganapati Puja. They performed Ganapati Puja when they were getting married. So in those times, people didn't have children, so before they got married, Ganpati was not born yet. So where did he come from if they performed Ganeshi Puja? They worship Adi Ganesh. Because God in our dharma, Sanatana Dharma, is consciousness. God is pure consciousness. So they worship Ganesha, but then Ganesha has to come as Siddhi Vinayak Ganesha, Bala Ganesha, Taruna Ganesha, and all these kind of things. So he came when Parvati Mata afterwards made him from her body. You all know the story. There was a big fight between him, Vinayak, and Lord Shiva, because Shivji could not recognize who he was. When Shivji was coming home, the Lord took his Trishul, separated the head from the body, and then Ma Parvati, out of her greatness and powers, told Shiva that if life is not restored to her son, then the world will be destroyed through her powers. Shivji Bhagwan placed the elephant's head on Ganesha and gave him back life. He became Ganesha, or the leader of the Ganas, the leader of all Shivji's followers. And from that day, we know him as Ganapati. We worship him with, the elephant head. Ganapati Visarjan, or Ganapati, today is that day when he came into this world. Now, what does this have to do with Ganapati Visarjan? In India, they will start his puja today, and for 2 weeks they'll do puja to him, and on the last day before Pitri Paksh, they place him in the water. Why 2 weeks? Why? Where has this come from? Please listen very carefully. This is not a Vedic tradition. Ved mein nahi likhe hai. It's not in the Vedas, it's not in the Puranas, it is not in any books that you must worship Ganesha 2 weeks and then put the clay idol in the water. So how did this start? The Visarjan part I'm talking about. Last year when we did Ganapati Chaturthi Puja here, 1 week after the Murti was placed in the water, and some people had issues with that. Say, Panditji, India do 2 weeks, how you do 1 week? And because you know the thing, monkey see, monkey do.
So please know that you can do this Ganapati Puja today, and tonight you can do the Visarjan. You can do the Visarjan tomorrow, put it in the lake tomorrow. There is no Vedic requirements, there is no Puranic requirements. I have said this so many times, so please understand. Now, why they do it 2 weeks? There was one man by the name of Lokmanya Tilak. In the revolutionary time, he thought of a way to bring people together. And he started this movement of the Visarjan. Now today, according to the books, is Ganapati Chaturthi, but the Visarjan part he brought together. He brought people together from all walks of life. And if you all have friends in India or family in India, I do know how it works because from work, a lot of my resources are from India. These 2 weeks, you can't find them. They are all over the place. They're closed down because they have big festivities and so on. So the social norm is that puja is done for 2 weeks and then the Ganesha is placed in the water. The reason behind this is this Ganesha that we have here is a Parthiv Ganesha, meaning it is a Ganesha made of clay. And naturally, as you know, when you take clay and you put it on your body and you wash the clay off, it takes away the impurities from the skin, right? And the message behind that is then when we worship Ganesha for these number of days, he will draw away the negativities from our lives, the impurities from our lives. That's why the Parthiv Ganesha is so very powerful. Just like the Parthiv Linga, the mud lingam. That he will draw away the negativities and he will leave us with only that which is positive and blissful. So why are we here today? We are here to celebrate the Lord's coming into this world in the form of Ganapati. He's never born, but today he came into this world as this form. And it is our prayer that Bhagwan Ganesha continue to draw and to attract and to magnetize all your negativities. And please don't tell me you don't have any, because that's not nice. We all have a little tiny drop of it inside of us. That's why we're praying every day for the Lord to take charge of that. So that is what we're doing here, so that the Lord will take care of our negative energies. So we'll do the Pran Pratishta. Everybody will have a chance to come today and to offer something to the Lord, Bhagwan Ganesha, to at least put a little milk at his feet, or whatever we decide to ask you to do. Of course, you will come and offer dulv grass if you have. If you don't have, we have enough here for you. I think we have a whole tray here. And then we'll celebrate after. Bole Ganpati Bhagavan ki jai. Clasp your hands, everyone. Om Gam Ganapataye Namaha. Om Gam Ganapataye Namaha. Om Gam Ganapataye Namaha. Gam Ganeshaya Vidmahe Vakratundaya Dhimahi Tanno Danti Prachodayat. Moshak Vahana Modaka Hasta Chamar Karuna Vilambita Sutra Vamana Rupa Maheshwara Putra Sri Vigna Vinashanam Padharan Namostute. Om Gam Ganapataye Namaha. Dhyanam Samarpayami Namaha. Om Avahanam Gajananam Bhutaganadi Sevitam Kapitta Jambu Phalacharu Bhakshanam Umasutam Shoka Vinashakarakam Namami Vigneshwara Pada Pankajam. Om Gam Ganapataye Namaha. Avahanam Samarpayami Namahagum. Asanam Parami Namahagum. Ehi Hiramba Mahesha Putra Samasta Vigno Ghavinasha Daksha Mangalya Pujam Pratama Pradhanam Grahana Pujam Bhagavan Namaste. Om Gam Ganapataye Nama. Asanam Samarpayami Namahagam. Om Gam Ganapataye Nama. Atha Prana Pratishtantu. Om Iti Pranaya Namaha.
व्यानाय नमः उदानाय नमः समानाय नमः प्राणापान व्यान उदान समानाय नमः पंचप्राण प्रतिष्ठन्तु ओम गम गणपतये नमः तनोत्वरिष्ठगं यज्ञगं समिमं दधातु विश्वे देवा सैहमादयन्तामोग्वं प्रतिष्ठा एष वै प्रतिष्ठानाम यज्ञो यत्रेतेन यज्ञेन यजन्ति सर्वमेवा प्रतिष्ठितं भवतु इति गं गणपतये नमः प्राणा प्रतिष्ठन्तु बोले गणपति भगवान की. Before we even start worshipping, we have to do some very intense chanting. This chanting is called the Ganapati Atharva Shirsham. We chant it 12 times, and it takes a little bit, so the boys will chant a little bit faster today. But this is very important for all of you, wherever you're sitting. Just sit and clasp your hands and pray. There's a very powerful chanting. It comes from the Vedas, and it was created by Bhagwan Shivji himself. I'll explain a little bit as we go on later to tell you about the power of Bhagwan Shri Ganapati Atharva Shirsham. Tvam Mooladharastatosi Nityam Tvam Shakti Trayatmaka Tvam Yogino Dhyayanti Nityam Tvam Brahmas Tvam Vishnu Tvam Rudras Tvam Indras Tvam Agnis Tvam Vayus Tvam Suryas Tvam Chandrama Tvam Brahma Bhur Bhuva Swaro. He is everything. In him are all the powers of Brahma, Vishnu, Mahesh. He is Mooladhara. He resides at the Mooladhara. And so many things about him. But for now, we'll start the chanting for 12 times. So please sit tight, clasp your hands, and just meditate upon Ganesh Bhagwan. I'll start first, so I'll set the pace. So Om Gam Ganapataye Namaha Swasti na Indro Vruddhashravaha Swasti na Pusha Vishwavedaha Swasti no Sthariksho Varishthanemihi Swasti no Brihaspatir Om Bhadram Karnebihi Suniyama Devaha Bhadram Pashyemakshabhija Yatraha Sire Range Sashavagam Swasti no Bihi Vyashemahi Devahitam Ganapataye Namaha Om Nam Namaste Ganapataye Tvameva Pratyaksham Tattvamase Tvameva Kevalam Kartasi Tvameva Kevalam Dhartasi Tvameva Kevalam Hartasi Tvameva Sarvam Khalvidam Brahm Tvam Sakshadatmasi Nityam Ritam Vachmi Satyam Vachmi Avattvamam Avavaktaram Avashrutaram Avadhataram Avadhataram Avapaschata Tava Purasta Tava Chotarata Tava Avachodhvata Tava Dharatat Sarvatomam Pahi Pahi Samantat Tvam Vangmayas Tvam Chinmayah Tvam Anandamayas Tvam Brahmamaya Tvam Satchidananda Dvitiyo Vasi Tvam Pratyaksham Brahmasi Tvam Jnanamayo Vijnanamayo Vasi Sarvam Jagadidam Tvatto Jayate Sarvam Jagadidam Tvataschishtati Sarvam Jagadidam Tvailaimeshati Sarvam Jagadidam Tvai Pratyeti Tvam Bhumirapo Nalo Nilo Nabaha Tvam Chatvari Vakpadani Tvam Gunatrayatita Tvam Avasthayatita Tvam Dehatrayatita Tvam Kalatrayatita Tvam Mooladharastatosi Nityam Tvam Shaktitrayatmaka Tvam Yogino Dhyayanti Nityam Tvam Brahmas Tvam Vishnus Tvam Rudras Tvam Indras Tvam Agnis Tvam Vayus Tvam Suryas Tvam Chandramas Tvam Brahma Bhurbhuva Ganadhim Purmamucharya Varnadim Taranantaram Manustvar Partaraha Ardhendu Tare Naruddham Me Tattva Manusharupam Gakaraha Purvarupam Makaro Madhyamarupam Anuswarischantyarupam Vindurtarurupam Nadah Sandhan Sri Saisha Ganesha Vidyam Ganakarishi Nijit Gayatri Chanda Sri Mahaganapatir Devata Om Gam Ganapataye Nama Ekadantaya Vidmahe Vakrutundaya Dhimahi Tanno Danti Prachodayat Ekadantam Chaturhastam Pashamam Kushadaranam Mridam Chavardam Hastay Vibrana Mushakat Raktam Lambodaram Shurpakam Raktavasasam Raktagandhanuliptangam Raktapushpai Subhujitam Jagatkaranamachyutam Mavirabhutam Sashishtaro Prakriti Purushat Param Evam Dhyayantiyo Nityam Sayogi Namaste Lambodaraye Kadantaye Vigna Vinashane Shivasutaye Shri Vardhamotaya
त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं हृतं वच्मि सत्यं वच्मि अवतमाम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचारम् अवशिष्यम् अवपश्चातात् अवपश्चात् अवतोत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अधराधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दतुतियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वतस्तिष्ठति सर्वं जगदिदं त्वयलयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्वरों गणाधिं पूर्वमुच्चार्य वर्णाधिं तरनतनम् अनुस्वार परतरः अर्धेन दुस्तां तारेण रुद्रम् एतत्त्वमनुष्वरूपं ककारः पूर्वरूपमकारो मध्यमरूपम् अनुस्वारश्चान्तिरूपं बिन्दुरतररूपं नादाः सन्धानां संहिता सन्धिः सैषा गणेश विद्या गणकर्षिः निचित् गायत्री चन्द्रः श्रीगणपति ओम गम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् इदं हस्तं पाशं कुशधारणं हृदं च वरदं हस्ते पिप्राणां मूषकत्वचं रक्तं लम्बोदरं शूर्पकर्णकं रक्तावाससं रक्तकण्डनुलिप्ताङ्गां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च शिवशरो प्रकृते पुरुषा परम् एवं ध्यायति यो नित्यं स योगी योगिनां वर नमो व्रातपते नमो गणपतये नमः प्रवर्तपते नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्न विनाशिने शिवस्ताय श्रीवरदमूर्तये नमः हर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् श्रोतारम् अवधातारम् अवधातारम् अवनूषाम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवतोत्रातात् दक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दतुतियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगिदं तत्तो जायते सर्वं जगिदं ततश्तिष्ठति सर्वं जगिदं त्वेलेमेषति सर्वं जगिदं त्वे प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं ब्रह्मा भूर्भुवस्वरों गणादीं पूर्वमुच्चार्य वर्णादीं तरणं तरम् अनुस्वार परतरः अर्धेन्दुलुसनं तारेण रुद्रम् एतत्तममुष्यरूपं गकारः पूर्वरूपमकार्यो मध्यमरूपम् अनुस्वाचान्तरूपं भिन्नतरूपं नादसन्धानां संहिता सन्धि शेषा गणेश विद्या गणकृषि श्री महागणपति देवता ओम गम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारणं मृदं च वरदं हस्ते बिभ्राणमुष्टकत्मजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तावासं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः प्रातपते नमो गणपते नमः प्रमपते नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानवशिष्यम् अववस्सादात् अववृस्तात् अवोत्तरादात् अवदक्षिणादात् अवचोर्धातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दतुतियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं दत्तजायते सर्वं जगदिदं दत्तस्तिष्ठति सर्वं जगदिदं द्वैलयमेष्यति सर्वं जगदिदं द्वै प्रत्येति त्वं भूमिरापनलो निलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारा स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवस्वरां गणादीन् पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुश्च
अनुस्वर परतरः अर्धेन्दुलसिदं तारेण रुद्धं एतदमनुस्वरूपं गकारपूर्वमरूपम् अकारो मध्यमरूपम् अनुस्वारसाञ्चरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धिः सहसा गणेशविद्या गणकरिषे निसृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशाङ्कुशमधारिणं व्रजञ्जवरदमस्त्रे बिभ्राणमुषगध्वजां रक्तं लम्बोदरं स्वरूपकर्णकं रक्तभाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पसुपूजितां भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं सृष्टादौ प्रकृते वृषात्परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमो व्रातपदये नमो गणपतये नमः प्रथमपदये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नाशिने सुतसुताय श्रीवरदमूर्तये नमः नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानं शिष्यम् अववस्तादात् अवपुरस्तात् अवोत्तरादात् अवदक्षिणादात् अवचोर्धादात् अवाधरादात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्ददित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तज्जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयैलयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरं गणादीन् पूर्वमुच्चार्य व्रणादिस्तदनन्तरम् अनुस्वर परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तमनुस्वरूपं गकारपूर्वमरूपम् अकारो मध्यमरूपम् अनुस्वारसान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धिः सहसा गणेशविद्या गणकरिषे निसृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशाङ्कुशमधारिणं रदञ्जवरदं हस्त्रे बिभ्राणमुषगध्वजां रक्तं लम्बोदरं स्वरूपकर्णकं रक्तभाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतां सृष्टादौ प्रकृते वृषात्परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः गणपतये प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं कल्विदमिदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं च वच्मि सत्यं वच्मि अवत्माम् अवक्तारम् अशोतारम् अवरातारम् अवानुचानवशिष्यम् अवशातात् अवपुरस्तात् अवचोदातात् अवक्षणातात् अवचोदवातात् अवचोदातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयस्त्वम् आनन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दद्वितीयोऽसि त्वं सक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वरसृष्टिते सर्वं जगदिदं त्वयलयमेशिष्टे सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नमः त्वं चत्वारि पाक्वदानि त्वं गुणत्रयतीत्यः त्वम् अवस्थत्रयातीत्यः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं ब्रह्मणो जायन्ति यो नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मा भूर्वासरो हरिं पूर्वमुच्चार्य वरादिं तरान्तरः अनुस्वारा परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुष्यरूपं गकारो पूर्वरूपम् अनुस्वारोत्तमरूपम् अनुस्वारश्चान्त्यरूपं विन्दुरुत्तररूपं नारसन्धानं सहिता सहितिः सैषा गणेशविद्यः गणकऋषि गायत्री छन्दः ॐ गं गणपतये नमः
एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशराननं ररं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकं रक्तकं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पशुतं भक्तानुकाम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं सशिष्टादो प्रकृतिपुरुषार्पणम् एवं ध्यायन्ते यो नित्यं स योगी योगिनावरः नमो नमो ब्रह्मपतये नमो गणपतये नमः परमपतये नमस्ते स्थिलम्बोदराय कनन्ताय विघ्नविनाश शिवसुताय वरदमूर्तये नमः। त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं मृतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानवशिष्यम् अववस्तादात् अवव्रस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्धातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तज्जायते सर्वं जगदिदं तत्तस्तिष्ठते सर्वं जगदिदं त्वयैलेमेष्यते सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापणनो निरो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारास्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवस्वरं गणादीन् पूर्वोच्चार्य व्रणादिस्तदनन्तरम् अनुस्वर परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्मनुस्वरूपं गकारपूर्वं रूपम् अकारो मध्यमरूपम् अनुस्वारसान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धिः सहिता गणेशविद्या गणकरिषे निःसृत गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशाङ्कुशमधारिणं रदं च वरदं हस्त्रैः बिभ्राणमुषकध्वजं रक्तं लम्बोदरं स्वरूपकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैषु पूजितं भक्तानुकम्पिनं देवं जगत्कारणमज्जुताम् आविर्भूतां च सृष्टादौ प्रकृते वृषात्परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनाम्बर नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय कदन्ताय विघ्ननाशिने शिवसुताय श्रीभरतमूर्तये नमः। त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुषामवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवक्षोढ्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दातुतियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगिदं त्वत्तो जायते सर्वं जगिदं त्वदशिष्यति सर्वं जगिदं त्वयैलेमेषति सर्वं जगिदं त्वयि प्रत्येति त्वं भूमिरापो लोलिनो नभः त्वं चत्वारि वापधानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वम् ऊर्ध्वस्वरो गणादीं पूर्ववच्चार्य वर्णादीं तनं तरम् अनुस्वार परतः हरदेन्दुलसतं तारेण रुद्रम् एतत् मम स्वरूपं गकार पूर्वरूपम् अकार्यो मध्यमरूपम् अनुस्वारस्यान्तरूपं भिन्दृतरूपं नादसन्धानां संहिता सन्धि सैषा गणेशविद्या गणकऋषिः निषिद्गायत्रीछन्दः गणपतिदेवता ॐ गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमकुशधारणं हृदं च वरदं हस्ते बिभ्राणामुष्टकत् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससां रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैषु पूजितं भक्तानुकाम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनाम्बरः नमो गणपतये नमः प्रभवतये नमस्ते स्वम्बोधराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः।
त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं तरसासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवतमामवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दतुत्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयलयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा अक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वम् ऊनाधारसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्वरों गणातिं पूर्वमुच्चार्य वर्णातिं तरनन्तरम् अनुस्वारपरतरः अरदेन दुलस्थितं तारेण रुद्रम् एतत्त्वमनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तररूपं बिन्दुरतररूपं नादः सन्धानां संहिता सन्धिः सैषा गणेशविद्या गणकर्षिः निचिद्गायत्रीछन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारणं हृदं च वरदं हस्ते बिभ्राणं मुषक्त्वचं रक्तं लम्बोदरं शूर्पकर्णकं रक्तावाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आवरभूतं च शिष्टारो प्रकृते पुरुषार्परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वर नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवस्ताय श्रीवरदमूर्तये नमः केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं त्वं साक्षादात्मासि नित्यं मृतं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमशिष्यम् अवपश्चातात् अवपुरस्तात् अवचोढ्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वदस्तिष्ठति सर्वं जगदिदं त्वयलयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थयातीतः त्वं देहत्रयातीतः त्वं कालत्रयात् त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकां त्वं योगिनो ध्यायन्ति नित्यं इन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवास्वरों गणाधिं पूर्वमुच्चार्य वर्णादिं तदनन्तरं मनुस्त्वारपरतरः हृदेन्दुरस्तं तारेण रुद्धं एतत्तमनुष्यरूपं गकारः पूर्वरूपं मकारो मध्यमरूपं विन्दुत्तररूपं नादः सन्धानां संहिता सन्धिः श्री सैषा गणेश विद्यां गणकऋषि निषद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारणं मृदं च वरदं हस्तये बिभ्राणामुष रक्तं लम्बोदरं शूर्पकर्णकं रक्तावासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकाम्पिनं देहं जगत्कारणमुच्युतम् आविर्भूतं दाशिष्टारो प्रकृतिपुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिना वरा ॐ नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने ॐ एक और वन मोर 10 ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमशिष्यम् अवपश्चातात् अवपुरस्तात् अवाचोत्तरातात् अवादक्षिणातात् अवाचोढ्वातात् अवाधरातात् सर्वतो मां पाहि पाहि त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मका त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं
इंद्रस्तम अग्निस्तम वायुस्तम सूर्यस्तम चंद्रमासम ब्रह्मा भूर्भुवा सरोम गणाधिम पूर्णमुच्चार्य वर्णाधिम अनुस्वार परतरः हृदयतुलसं तारेण रुद्धं मे तत्त्व मनुष्य रूपं गकारः पूर्वरूपं मकारो मध्यम रूपं मनुस्वार शांत रूपं नादः संधानां संहिता संदेहि श्री साईश गणित विद्या गणेशरी एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारणं मृदं च वरदं हृदय ब्राह्मणं रक्तं लम्बोदरं शूर्पकं रक्तावासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकाम्पिनं देहं जगत्कारणमच्युतम् आविर्भूतं च शिष्टारु प्रकृति पुरुषात् परम् एवं ध्यायन्ति यो नित्यं नमो व्राजपते नमो गणपते ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानोमशिष्यम् अवपश्चातात् अवपुरस्तात् अवाच्वातात् अवाचोढ्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तष्टिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदान् त्वं गुणत्रयातीतः त्वम् अवस्थयात्रये त्वं त्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मका त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्वरो गणाधिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतरः अरदेन्दुदुस्तं तारेण रुद्धम् एतत्तौ मनुष्यरूपं गकारः अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं विन्दुरुत्तररूपं नादः संधानां संहिता संदेहि सैषा गणेश विद्या गणकऋषिः निचित गायत्री छन्दः ओम गम गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारणं हृदं च वरदं हस्ते बिभ्राणां मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तावाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकाम्पिनं देहं जगत्कारणमच्युतम् आविर्भूतं च शिष्टारो एवं ध्यायन्ति यो नित्यम् ओम नमो व्रातपतये नमो गणपतये नमो नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः सुरप्रियाय लंबोदराय सकलाय जगद्दिताय नागाननाय श्रुतियज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्तुते इति गणपति पूजनम ध्यानम. That is just the invocation of Lord Ganesha. We cannot worship a murti without life in it. We cannot worship a murti without pran pratishtha done in it. So it takes time to bring anything into this world. So we've done our best. 12 times Ganapati Atharvashesham. Now this idol is qualified for us to wash his feet
and hands and do the pujas. So we'll do that now. Om Gam Ganapataye Namaha Padhayo Padhayami Namaha Arghayo Arghayami Mukhyachmanyam Samarpaya Sarvange Snanam Samarpayami Namaha Panchamritamahasnanam Samarpayami Namaha Om Payaha Prithvyam Payo Shadisho Payo Divyantarikshe Payo Dha Payaswati Pradishasan Manastu Ketanaye Mano Ayasho Mano Goksho Mano Ashvi Shuririsha Mano Virana Rudrabhamino Vadhira Vishmanta Sada Mitva Havamahe Iti Gam Ganapataye Namaha Ganga Jajipra Yamuna Saraswati Godavari Saraswati Vetravati Chanarmada Sa Chandrabhaga Varuna Tvasi Nadi Kurvantuva Purnamano Iti Prana Pratishtantu Namaham Bole Ganpati Bhagavan Ki. We'll take 5 minutes and change him and give him his clothes while everybody will chant with me. Om Gam Ganapataye Namaha Om Gam Ganapataye Namaha. You have 5 minutes, eh? Om Gam Ganapataye Namaha Om Gam Ganapataye Namaha Om Gam Ganapataye Namaha Om Gam Everybody? Om Gam Ganapataye Namaha Om Gam Ganapataye Namaha Om Gam Ganapataye Namaha Om Gam Ganapataye Om Gam Ganapataye Namaha Om Gam Ganapataye Namaha. Om. Everybody, please chant after me. Om Srim Hrim Klim Glaum Gam Ganapataye Varvarade Sarvajanam me Vashamanaya Swaha Om Srim Hrim Klim Glaum Gam Ganapataye Varvarada Sarvajanam me Vashamanaya Swaha Om Srim Hrim Klim Glaum Gam Ganapataye Varvarada Sarvajanam me Vashamanaya
Swaha. Om. Once more. Srim. You're supposed to chant after me, but you're chanting with me. Good, good. Om. Srim. Hrim. Klim. Glaum. Garnapataye. Varvardha. Saraj janam me. Vashmanaya. Swaha. Bole Ganpati Bhagavan ki. So, everybody know the most famous story of Lord Ganesha? What is the most famous story of Bhagavan Ganesha? Most famous story of Bhagavan Ganesha is, when he run around his parents. He got a couple of body up front here, Bunbunai. When he run around his parents, exactly. When Bhagavan Ganesha and Kartikeya grew up, mother and father want to decide who should get married. It's a very fun Puranic story, Shiv Puran story. So they told both of them, you have to win a race first. You have to go around the world 7 times. Master the world 7 times. Kartikeya Bhagwan jump on his peacock, he started to fly around the world. He want to marry quick. Yeah, he want to rush. Ganpati Bhagwan stood up and he says, my mouse cannot go as that far, so what am I going to do? So he can't work hard. So he has to work smart. I love it when people say, I work hard. You got to work smart too. Well, Ganpati Bhagwan put both of his parents, I know this story because we go to this every year, Shivratri and thing. And he went around them 7 times with the mouse. Imagine Bhagwan Ganesha riding a mouse. So, it reminds me when I was little, I had a BMX bicycle back home. When I was little, I wasn't short. And there's this little BMX bicycle I used to ride, and everybody used to watch me and smile. Until one day my Guruji said, you know why they're smiling at you? I said, I have no idea. Perhaps they like my BMX bicycle. They said, no, you look like Ganesha on his rat. I said, okay, I will take that as a compliment. Because I was a big kid. And from young I was big. Anyways. So he put his parents and he went around them 7 times. And then he says, mother and father, it's time for me to marry. Ma Parvati says, Ganesh, you haven't even started the races yet. You got to go around the world. And you know, the Puranic teaching tells us Ganeshji Bhagwan give both of them a very fitting answer. Bhagwan Ganesh says, Mata, isn't it both of you who told the world that our parents are our world? You told us that the parents is your world. What is the purpose? All right, not too much. What is the purpose of worshiping the world and go around the world when you can't go around your parents? What is the purpose of not honoring your parents but honoring the world? And he gave them a fitting, long reply. And both of them, of course, were very pleased with his buddhi. Ganapati represents the sharpness of our intellect. And of course, they got him married. Very fun story. But Ganesha is a lot more serious than that. In the Sri Vidya tradition, Ganapati is worshipped first. The gurus will put you on something called, I think I'm over talking, but that's fine. They'll put you on a sadhana. Sadhana means a process that is never ending. But you got to put an ending to it sometime. So they put you on a sadhana, and then the first sadhana they'll put you on is called Ganapati sadhana for the Mooladhara chakra. Because the Ganapati Atharva Shirsham says, what the Ganapati Atharva Shirsham says? All right. Tvam means you. And who is you here? No. Ganesha. Tvam Mooladhara Stitosi Nityam. Ganesha, you, Tvam Mooladhar, at the Mooladhar, Stitosi Nityam. You are sitting at the Mooladhar. The Mooladhar is, you can think about it as the
lowest part of your upper body, right beneath there, at your spine. Tvam Muladhar Stito Sinityam. You reside at the Muladhar. And to have a glimpse of that chakra, you have to perform very, very intense sadhana to Ganesha. Not overnight thing, not weekend open chakra in Barbados. You have to complete something called Purascharan. Purascharan, depending on what guru you have, they will give you minimum. Chant the mantra, Om Srim Hrim Klim Glaum Gam Ganapataye Varavarada Sarva Janame Vashamanaya Swaha. That is one chant. The gurus will tell you, depending on how compassionate they are, the serious guru, minimum they'll give you to chant is 100,000 times mantra, 1 lakh. Purascharan is then, after 1 lakh, you have to do 10% in Tarpana, Ganapati Tarpana. So you have to make a Haldi Ganesha, and again, depending on what school you come from, and you do Tarpana. You place the water in your hand. Srim Hrim Klim Glam Gam Ganapataye Varavarada Sarvajanam Me Vashamanaya Swaha Tarpayami Namahagam Water. Srim Tarpayami Namahagam. Srim Hrim Klim Glam Gam Ganapataye Varavarada Sarvajanam Me Vashamanaya Swaha Tarpayami Namahagam. Hrim Tarpayami Namahagam. You see what I'm saying? Srim Hrim Klim Glam Gam Ganapataye Varavarada Sarvajanam Me Vashamanaya Swaha Tarpayami Namahagam. Srim Hrim Klim Tarpayami Namahagam. For every syllable, you have to do a tarpana on Ganapati. That is 10% of 100,000 times. Is how much? 10,000 tarpanas. 10,000. Then 10% of 10,000 is how much? It depends who use calculator here. 10% of 10,000, 1,000 times you have to do Havan. Srim Hrim Klim Glam Gam Ganapataye. I have to finish every stage. And then 10% of 1,000 is what? 100. Brahmana Bhojan. You feed 100 Brahmanas. Purascharan in certain traditions vary depending on who your guru is. But these things, this is the things, you know, according to the Hindu tradition, every day is a sadhana. We never end our sadhana. You never end our sadhana. That is why it's quite laughable when people are opening chakras in the weekend and charge you thousands of dollars. And they come here and laugh at me. Pandit Ardat, you try to think that we went to Barbados and we enjoyed the sunlight under the stars and we opened chakras. Good luck, God bless. 7 Janam now, I'm trying to open one, you know, open. Ganapati Bhagwan is Mooladhar. That is his power. Because if you're not stabilized, you cannot do anything. He represents stability in our lives. You have to be stable. When you master that, you go on to Swadhisthana, other things anyways. Well, let me give you some questions now about Ganesha. What is his color? What is his favorite color? Okay, let me hear. Orange. Good. What else? Yellow. Please don't look at my kurta and guess the color. That's not the color. What is the color? So we got red, yellow, orange. What about dye? Okay. White? Who said white? Somebody said white? Okay. What you say? You put up your hand? White? Okay. All right. If it's, at a certain point, I can tell when you're guessing. The color, according to the books, is what? This is the Vedas, that's not me. Raktam Lambodaram Shurpakarnakam Raktavasasam Rakta Gandha Nulepanam Rakta Pushpe Supujitam. Rakta means, not red. Not red. The color of Mooladhara is not orange, it is not yellow, it is a dark. Savitriji, what would you say the color? It's like a dark orange. Mango? It is not yellow, it is not red,
It is not orange. It is a dark orange that is closest to red. Now go and find that color and tell me what that is. Huh? Oopsie? Crimson. Auntie Kamal? You know your colors? Crimson tights? Crimson? When I be over red, orange, blue, black, yellow, green, purple. The other day somebody come and tell me, Pandiji, me like your lime marine kurta. I says, what? I know lime, I don't know about lime marine. Bhagwan Ganesha's color is Raktam Lambodaram Shurukam. It is closest to red. But since we don't know what crimson is, we can settle for whatever we think it is. Between a red and an orange. Okay. That's called Muladhar. That is his color. Raktam Lambodaram Shurukam Rakta Vasasam Rakta. Remember Rakta Beach? That's the guy. But he got nothing to do with Ganesha. Don't go spread rumors that Ganesha devotees Rakta Beach. Okay. Good. Next question. Raktam Lambodaram Surpakarnakam Raktavasam Raktakandam Bhaktanakapanam Deyam Jagatkarnamachana Avirabhutam Shash. Whose power is in Ganesha? When you worship Ganesha, who else you're worshipping? Why is he so great? Huh? Who is in him? Tvam Brahmastvam, Vishnustvam, Rudrastvam, Indrastvam, Agnistvam, Vayustvam, Suryastvam, Chandramastvam, Brahma, Bhur, Bhuva, Swarom. He is everything. All the devatas came together and placed their tejas in him. All the gods came together. That is why Ganpati Bhagwan is the first puja to be done in all worship. He's first. You have to master him, and then you master stability. I would like to ask all of you, whether it is Ganesh Chaturthi or not, you must worship Ganesh Ji every single day in your home. Whether it's Monday, Shivji, Tuesday, Hanumanji, worship him every day. Because when Ganesh Ji is worshipped every day, there is stability in our lives. Don't, now if you got Guru and you have time and things, that's fine, but chant Om Gam Ganapataye Namaha. Om Gam Ganapataye Namaha. Om Gam Ganapataye Namaha. That is a beautiful mantra to chant to Bhagwan Ganesha. And of course, you can learn advanced stuff when you graduate. But the point here is that this is the meaning of Bhagwan Ganesha. He's just not the elephant that we worship and things like that. He's more deeper than that. And please always have him in your day. Bole Ganpati Bhagwan ki jai. Now they put on some nice clothes and so on. Bring him. Let's do our puja. Then everybody is going to come. We invite all of you to bring your flowers and whatever you have and greet him today on his birthday. Om Dhupam Samarpayami Namahagam Brahmanosya Mukhamasit Bahurajanyakata Urotadaswayadvaisha Padhyagam Siddro Dhupamagrapayami Namaha. We need something put in Parsad. Om Chandrama Manaso Jata Chaksho Suryo Vajayata Dvayusha Pranasya Mukhadagmirajayata Dhupadipa Nivaranaye Namaha Naivedhayami Namaha Om Gam Ganapataye Namaha. Okay, so we have marigold. We'll give everybody one marigold. We don't have for sale because of the festivities. Ganesh Bhagwan is very popular.
So we'll try to give at least each family one. Bole Ganpati Bhagavan ki jai. Go like the diya we have to keep. She gave ready. You just flick out this thing. Deepam darshayami namaha. Bole Ganpati Bhagavan ki jai. While this is happening, whoever wants to sing can go sing, and we'll have Naivedyam and Surya. We'll offer the group, but you have to offer it to people that have not seen. A lot of people are very young and not seen. You offer it, and you can't share that out. Yeah, we don't. Everybody, please come. Om Gam, and please go sing bhajans. Everybody. Gam Ganapataye Namaha. Om Pranam Sorry for touch. Pratamam Tundam Cha Ekadantam द्वितीयकं कृष्णं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं च मलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजानन द्वादशायतानि नामानि प्रसन्ध्यम्यपते नर न च विघ्नभयं तस्य सर्वसिद्धिं करं प्रभो विद्यार्थी लभते विद्यां संवत्सरेण सिद्धिं च लभते नाशय संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य ॐ गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्. विनायका विनायका विघ्न विनाशक विनायका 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 विघ्न विनाशक विनायका विघ्न विनाशक सौख्य विनायक विश्व विभावक विनायका विघ्न विनाशक सौख्य विनायक विश्व विभावक विनायका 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 विघ्न विनाशक विनायका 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 विघ्न विनाशक विनायका गौरीतनय विनायक शंकर पार विनायक गौरीतनय विनायक शंकर पार विनायक कृष्ण नाहे विनायक मुशिक वाहन विनायक कृष्ण नाहे विनायक मुशिक वाहन विनायक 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 विघ्न विनाशक विनायक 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 विघ्न विनाशक विनायक मुशिर हंस विनायक चंद्रोल्लासुर विनायक मुशिर हंस विनायक चंद्रोल्लासुर विनायक शशिरा चंद्र विनायक मोर विराय विनायक शशिरा चंद्र विनायक मोर विराय विनायक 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 विघ्न विनाशक विनायक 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 विघ्न विनाशक विनायक विघ्न विनाशक सुख विनायक विश्व विभावक विनायक विघ्न विनाशक सुख
लोक विनायक विश्व विभावक विनायक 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 विघ्न विनाशक विनायक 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 विघ्न विनाशक विनायक गौरीतनय विनायक शंकरपाद विनायक गौरीतनय विनायक शंकरपाद विनायक गजनाहे विनायक मुश्रिक वाहन विनायक गजनाहे विनायक मुश्रिक वाहन विनायक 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 विघ्न विनाशक विनायक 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 विघ्न विनाशक विनायक मुषिरहंस विनायक चंद्रोल्लासित विनायक मुषिरहंस विनायक चंद्रोल्लासित विनायक शशिरा चंद्र विनायक मोरविराय विनायक शशिरा चंद्र विनायक मोरविराय विनायक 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 विघ्न विनाशक विनायक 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 विघ्न विनाशक विनायक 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 विघ्न विनाशक विनायक
जानकी पार्वती पिता महादेव जय गणेश जय गणेश जय गणेश देवा मात जानकी पार्वती पिता महादेवा एक दंत दयावन चार भुजाधारी एक दंत दयावन चार भुजाधारी माथे पर तिलक सो मूस की सवारी माथे पर तिलक सोए मूस की सवारी दुखियों के दुख हत परमानंद देव भगवन को भोग लग संत करे सेवा जय गणेश जय गणेश जय गणेश देवा मात जानकी पार्वती पिता महादेवा अंधन को आँख दे कुरियन को काया अंधन को आँख दे कुरियन को काया भांजन को पुत्र दे निर्धन को माया भांजन को पुत्र दे निर्धन को माया भव से पार करो ना भजन करो तेरा भगवान को भोगन संत करे सेवा जय गणेश जय गणेश जय गणेश देवा मात जानकी पार्वती पिता महादेवा जो तेरा ध्यान करे ज्ञान मिले उसको जो तेरा ध्यान करे ज्ञान मिले उसको छोड़ तुझे और भला जाऊं मैं किसको छोड़ तुझे और भला जाऊं मैं किसको एक कृपा कृपा कर कष्ट हरो मेरा भगवान को भोग लग संत करे सेवा जय गणेश जय गणेश देवा मात जानकी पार्वती पिता महादेवा एक दंत दयावन चार भुजाधारी एक दंत दयावन चार भुजाधारी माथे पर तिलक सो मूस की सवारी माथे पर तिलक सो मूस की सवारी दुखियों के दुख हर परमानंद देवा भगवान को भोग लग संत करे सेवा जय गणेश जय गणेश देवा मात जानकी पार्वती पिता महादेवा मात जानकी पार्वती पिता महादेवा मात जानकी पार्वती पिता महादेवा करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवां भवानी सहितं नमामि त्वमेव माता स पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं
रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयोद्धमुख्यं श्रीरामदूतं शरणं प्रपद्ये सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते शरणागत दीनार्थ परित्राणपरायणी सर्वसार्थि हरे देवी नारायणि नमोऽस्तुते। बोलिए भवानी शंकर भगवान की, वृंदावन बिहारी लाल की, लक्ष्मी नारायण भगवान की, सियावर रामचंद्र भगवान की, सूर्यादि समस्त नवग्रह देवताओं की, पवन सुत हनुमान जी महाराज की, बाल मुकुंद भगवान की, विघ्न विनायक गणेश जी महाराज की, लक्ष्मी मैया की, शरणेश्वरी माता दुर्गा की, सरस्वती मैया की, सत्यनारायण भगवान की, सूर्य नारायण भगवान की, नवदुर्गा भवानी की, गंगा माता की, सत्य सनातन धर्म की, चतुर्थी महोत्सव की, गणपति महाराज की। जय जय श्री राधे, जय जय श्री राधे, जय जय श्री सीताराम। नमः पार्वती पतये हर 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 महादेव शंभो। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामय, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वरा, गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। मंगलम भगवान विष्णु, मंगलम गरुड़ध्वज, मंगलम पुंडरीकाक्ष, मंगलाय तनो हरि। ओम द्योः शान्तिरन्तरिक्षगो शान्तिः, पृथिवी शान्तिरापः शान्तिरौषधयः शान्तिः, वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः, सर्वगो शान्तिः शान्तिरेव शान्तिः, सामा शान्तिरेधि। ओम शान्तिः शान्तिः शान्तिः। ओम सुशान्तिर्भवतु।